हरिकृष्णः श्रीमद्भगवद्गीता चेप्टर् Number 10. वास् नम्बर् टेन् तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं ये नामाम् उपयन्ति ते तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं ये न माम् उपयन्ति ते तेषां सततयुक्ताना भजता प्रीतिपूर्वक ददामी तं ये नाम उपयान्ति ते अनुवाद जो प्रेम पूर्वक मेरी सेवा करने में निरंतर लगे रहते हैं उन्हें मैं ज्ञान प्रदान करता हूँ जिसके द्वारा वे मुझ तक आ सकते हैं